श्री गायत्री गायत्रीरामायणं तपस्वाध्यायनिरदं तपस्वे वाग्विदाम्बरं नारदं परिभप्र च वाल्मीकिर्मुनिपुङ्गवः सहत्वा राक्षसान् सर्वान् यज्ञान् रघुनन्दन ऋषिभिपूजितस्तत्र यथेन्द्रो विजये पुरा विश्वामित्रस्तु धर्मात्मा श्रुत्वा जनगभाषिदं वल्सरामधनुः पश्य इति तुष्ट्यावास्य तदा वंशं प्रविश्य सविशां पदे शयनीयं नरेन्द्रस्य तदा साध्यव्यधिष्ठिद वनवासं हि संज्ञाय सांस्याभरणानि च भर्तारमनुगच्छन्त्यै सीतायै श्वशुरो ददौ राजा सत्यं च धर्मं च राजा कुलवदां कुलं राजा मातापिता चैव राजा हितकरो नृणाम् निरीक्ष्य सन्मुहूर्तन्तु ददर्श भरतो गुरुम् उडजे राममासीनं जडावल्कलधारिणम् यदि बुद्धिकृदा द्रष्टुम् अगस्त्यं तं महामुनिम् अद्यैव गमने बुद्धिं रोजयस्य महाशय भरदस्यार्यपुत्रस्य श्वश्रुणा मम च प्रभो मृगरूपमिदं व्यक्तं विस्मयं जनयिष्यति गच्छ शीघ्रमिदो राम सुग्रीवं तं महाबलं वयस्यं तं कुरुक्षिप्रं इदो गत्याद्य राघव देशकालो प्रदीक्षस्व क्षममाणप्रिया प्रिये सुखदुःखसहकाले सुग्रीववशगो भव मन्द्यास्ते ताबसा सिद्धा स्तबसा विधकल्मषा प्रष्टव्या प्रवृत्ति प्रवृत्तिविनयान्विदयी सनिर्जित्य पुरीं श्रेष्ठां लां तां कामरूपिणीं विक्रमेण महा हनुमान्मारुदात्मज धन्यादेया स गन्धर्वा सिद्धाश्च परमर्षय मम पश्यन्ति येनाथं रामं राजीवलोचनम् मङ्गलाभिमुखी तस्य सा तदासीन्महाकवे उभदस्ते विशालाक्षी प्रयदाहव्यवाहनम् हिदं महार्थं मृदुहेतुसंमिदं निशम्य निशम्यतद्वाक्यमुपस्थितज्वर प्रसङ्गवानुत्तरमेदब्रविल् धर्मात्मा राक्षसश्रेष्ठ सम्प्राप्तोऽयं विभीषण लङ्कैश्वर्यं ध्रुवं श्रीमानयं प्राप्नोत्य खण्डकम् यो वज्रपादाशनिसन्निपादान्न चुक्षुभेनापि च चजालराजा सरामबाणापि कदोपृशार्थ चजाल चाभञ्ज मुमोचवीर प्रष्टव्याजाभिसीदाया प्रवृत्तिविनयान्विदै तं मन्ये राघवं वीरं नारायणमनामयम् नयेदधृशिरे रामं चिन्तन्तमरिवाहिनीं मोहिता परमास्त्रेण गान्धर्वेण महात्मना प्रणम्य देवताभ्यश्च ब्राह्मणेभ्यश्च मैथिली बन्दाञ्जलिपुडचेदमुवाजाग्नि समीपद चलनाल्पर्वतेन्द्रस्य गणादेवाश्च कम्बिदा च जालपार्वती चाभि तदा श्लिष्टा महेश्वरम् भार्यापुत्रा परं राष्ट्रं भोगाचादनभाजनं सर्वमेवाभिभक्त नो भविष्यदि हरीश्वर यामेव रात्रिं शत्रुघ्न पर्णशालां समाविशल् त्वमेव रात्रिं सीताभि प्रसूददारकद्वयम्